दुर्गापञ्चरत्नम् ते ध्यानयोगानुगता अपश्यन् त्वमेव देवीं स्वगुणैर्निगूढां त्वमेव शक्तिः परमेश्वरस्य मां पाहि सर्वेश्वरि मोक्षदात्री देवात्मशक्तिः श्रुतिवाक्यगीता महर्षिलोकस्य पुरः प्रसन्ना गुहापरं व्योम सतः प्रतिष्ठा मां पाहि सर्वेश्वरि मोक्षदात्री परास्य शक्तिः विविधैव श्रूयसे श्वेतास्व्याख्योदितदेवि दुर्गे स्वाभाविकी ज्ञानबलक्रियाते मां पाहि सर्वेश्वरि मोक्षधात्री देवात्मशब्दे सिवात्मभूत यत्कूर्म विवृत्य त्वं पासविच्छेदकरी प्रसिद्ध मां पाहि सर्वेश्वरि मोक्षदात्री त्वं ब्रह्म च विविधा मयूरि ब्रह्मप्रतिष्ठास्युपदिष्टा गीता ज्ञानस्वरूपात्मतयाखिलानां मां पाहि सर्वेश्वरि मोक्षदात्रि मां पाहि सर्वेश्वरि मोक्षदात्रि ఇది శ్రీ చంద్రశేఖరేంద్ర కృతం దుర్గా పంచరత్నం సంపూర్ణం